Ram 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 Sarvebhyah. Welcome to Bhagavata Bhava, class 23. Gurureva gatir gurumeva bhaje, gurunaiva sahasmi namo gurave, na guroh paramam shishurasmi guroh, matirasti gurau mama pahi guro. जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. We had completed 10 verses, 11, 10 verses we had completed last class. We shall begin from the 11th verse. Bhaktim muhuhu. भक्तिं मुहुः, भक्तिं मुहुः। Pravahatam. प्रवहतां, प्रवहतां। Tvayi me prasangah. त्वयि मे प्रसङ्गः, त्वयि मे प्रसङ्गः। Bhuyadananta. भूयादनन्त, भूयादनन्त। Mahatam. महतां, महतां। Amalashayanam. अमलाशयानाम्, अमलाशयानाम्। Yenanjasa. येनाञ्जसा, येनाञ्जसा। Ulbanam. उल्बणम्, उल्बणम्। Uruvyasanam bhavabdhim. उरुव्यसनं भवाब्धिम्, उरुव्यसनं भवाब्धिम्। Neshye. नेष्ये, नेष्ये। Bhavadgunakatha. भवद्गुणकथा, भवद्गुणकथा। Amritapanamatah. अमृतपानमत्तः, अमृतपानमत्तः। Bhaktim muhuh pravahatam. भक्तिं मुहुः प्रवहतां, भक्तिं मुहुः प्रवहताम्। Tvayi me prasangah. त्वयि मे प्रसङ्गः, त्वयि मे प्रसङ्गः। Bhuyadanantamahatam. भूयादनन्तमहतां, भूयादनन्तमहताम्। Amalashayanam. अमलाशयानाम्, अमलाशयानाम्। Yenanjasolbanam. येनाञ्जसोल्बणम्, येनाञ्जसोल्बणम्। Uruvyasanam bhavabdhim. उरुव्यसनं भवाब्धिम्, उरुव्यसनं भवाब्धिम्। Neshye bhavadguna. नेष्ये भवद्गुण, नेष्ये भवद्गुण। Kathamritapanamatah. कथामृतपानमत्तः, कथामृतपानमत्तः। Bhaktim muhuh pravahatam tvayi me prasangah. भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गः, भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गः। In me prasangah, try to give dvitva for pakara. Tvayi me prasangah. Once more. त्वयि मे प्रसङ्गः, त्वयि मे प्रसङ्गः। Bhuyadanantamahataamalashayanam. भूयादनन्तमहताममलाशयानाम्। भूयादनन्तमहताममलाशयानाम्। येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिम्। येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिम्। येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिम्। नेष्ये भवद्गुणकथामृतपानमत्तः। नेष्ये भवद्गुणकथामृतपानमत्तः। नेष्ये भवद्गुणकथामृतपानमत्तः। Full verse. भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गः भूयादनन्तमहताममलाशयानाम्। येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः। Very good. तेन स्मरन्ति। तेन स्मरन्ति। तेन स्मरन्ति। अतितराम्। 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 प्रियमीशमर्त्यम्। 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 ये चान्वदः। ये चान्वदः। ये चान्वदः। सुतसुहृत्। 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 गृहवित्तदाराः। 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 ये त्वब्जनाभ। ये त्वब्जनाभ। ये त्वब्जनाभ। भवदीय। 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 पदारविन्द। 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 सौगन्ध्य। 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 लुब्धहृदयेषु। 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 कृतप्रसङ्गाः। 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 तेन स्मरन्त्यतितराम्। तेन स्मरन्त्यतितराम्। तेन स्मरन्त्यतितराम्। प्रियमीशमर्त्यम्। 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 ये चान्वदः। ये चान्वदः। ये चान्वदः। सुतसुहृद्गृहवित्तदाराः। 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 ये त्वब्जनाभ। ये त्वब्जनाभ। ये त्वब्जनाभ। भवदीयपदारविन्द। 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 सौगन्ध्यलुब्धहृदयेषु। सौगन्धयुग्धहृदये सौगन्ध सौगन्ध्यलुब्धहृदयेषु। सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। Only half half. सौगन्ध्यलुब्धहृदयेषु। सौगन्ध्यलुब्धहृदयेषु। कृतप्रसङ्गाः। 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 तेन स्मरन्त्यतितरां प्रियमीशमर्त्यम्। तेन स्मरन्त्यतितरां प्रियमीशमर्त्यम्। तेन स्मरन्त्यतितरां प्रियमीशमर्त्यम्। ये चान्वदः सुतसुहृद्गृहवित्तदाराः। ये चान्वदः सुतसुहृद्गृहवित्तदाराः। ये चान्वदः सुतसुहृद्गृहवित्तदाराः। ये त्वब्जनाभभवदीयपदारविन्द। ये त्वब्जनाभभवदीयपदारविन्द। ये त्वब्जनाभभवदीयपदारविन्द। पदारविन्द सौगन्ध्यलुब्धहृदयेषु। पदारविन्द सौगन्ध्यलुब्धहृदयेषु। पदारविन्द सौगन्ध्यलुब्धहृदयेषु। हृदयेषु कृतप्रसङ्गाः। हृदयेषु कृतप्रसङ्गाः। हृदयेषु कृतप्रसङ्गाः। ते न स्मरन्त्यतितरां न, ये त्वब्जनाभभवदीयपदारविन्दसौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। ये त्वब्जनाभभवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। ये त्वब्जनाभभवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। ते न स्मरन्त्यतितरां प्रियमीशमर्त्यं ये चान्वदः सुतसुहृद्गृहवित्तदाराः। ये त्वब्जनाभभवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। तिर्यङ्नग। तिर्यङ्गद तिर्यङ् तिर्यङ्नग। तिर्यङ्नग तिर्यङ्नग। द्विजसरीसृप। द्विजसरीसृप द्विजसरीसृप। देवदैत्य। देवदैत्य देवदैत्य। मर्त्यादिभिः। मर्त्यादिभिः मर्त्यादिभिः। परिचितम्। परिचितं परिचितं। सदसद्विशेषम्। सदसद्विशेषं सदसद्विशेषं। रूपं स्थविष्ठम्। रूपं स्थविष्ठं रूपं स्थविष्ठम्। अजते। अजते अजते। महदाद्यनेकम्। महदाद्यनेकं महदाद्यनेकं। नातः परम्। नातः परं नातः परं। परमवेद्मि। परमवेद्मि परमवेद्मि। न यत्र वादः। न यत्र वादः न यत्र वादः। तिर्यङ्नगद्विज। तिर्यङ्नगद्विज तिर्यङ्नगद्विज। सरीसृपदेवदैत्य। सरीसृपदेवदैत्य सरीसृपदेवदैत्य। मर्त्यादिभिः परिचितम्। मर्त्यादिभिः परिचितं मर्त्यादिभिः परिचितम्। सदसद्विशेषम्। सदसद्विशेषं सदसद्विशेषम्। रूपं स्थविष्ठमजते। रूपं स्थविष्ठमजते। रूपं स्थविष्ठमजते। महदाद्यनेकम्। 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 नातः परं परमवेद्मि। नातः परं परमवेद्मि। नातः परं परमवेद्मि। न यत्र वादः। न यत्र वादः। न यत्र वादः। तिर्यङ्नगद्विजसरीसृप। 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 देवदैत्यमर्त्यादिभिः। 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 परिचितं सदसद्विशेषम्। परिचितं सदसद्विशेषम्। परिचितं सदसद्विशेषम्। तिर्यङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितं सदसद्विशेषम्। तिर्यङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितं सदसद्विशेषम्। तिर्यङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितं सदसद्विशेषम्। रूपं स्थविष्ठमजते महदाद्यनेकम्। रूपं स्थविष्ठमजते महदाद्यनेकम्। रूपं स्थविष्ठमजते महदाद्यनेकम्। नातः परं परमवेद्मि न यत्र वादः। नातः परं परमवेद्मि न यत्र वादः। नातः परं परमवेद्मि न यत्र वादः। तिर्यङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितं सदसद्विशेषम्। रूपं स्थविष्ठमजते महदाद्यनेकम्। नातः परं परमवेद्मि न यत्र वादः। कल्पान्ते। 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 एतदखिलम्। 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 जठरेण गृह्णन्। जठरेण गृह्णन्। जठरेण गृह्णन्। शेते पुमान्। शेते पुमान्। शेते पुमान्। स्वदृगनन्त। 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 सखस्तदङ्के। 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 यन्नाभि। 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 सिन्धुरुह। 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 काञ्चनलोकपद्म। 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 गर्भेद्युमान्। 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 भगवते। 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 प्रणतोऽस्मि तस्मै। प्रणतोऽस्मि तस्मै। प्रणतोऽस्मि तस्मै। कल्पान्त एतदखिलम्। कल्पान्त एतदखिलम्। कल्पान्त एतदखिलम्। जठरेण गृह्णन्। जठरेण गृह्णन्। जठरेण गृह्णन्। शेते पुमान् स्वदृक्। शेते पुमान् स्वदृक्। शेते पुमान् स्वदृक्। अनन्तसखस्तदङ्के। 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 यन्नाभिसिन्धुरुह। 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 काञ्चनलोकपद्म। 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 गर्भेद्युमान्। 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 भगवते प्रणतोऽस्मि तस्मै। भगवते प्रणतोऽस्मि तस्मै। भगवते प्रणतोऽस्मि तस्मै। कल्पान्त एतदखिलं जठरेण गृह्णन्। कल्पान्त एतदखिलं जठरेण गृह्णन्। कल्पान्त एतदखिलं जठरेण गृह्णन्। शेते पुमान् स्वदृगनन्तसखस्तदङ्के। शेते पुमान् स्वदृगनन्तसखस्तदङ्के। शेते पुमान् स्वदृगनन्तसखस्तदङ्के। यन्नाभिसिन्धुरुह काञ्चन। यन्नाभिसिन्धुरुह काञ्चन। यन्नाभिसिन्धुरुह काञ्चन। लोकपद्मगर्भेद्युमान्। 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 भगवते प्रणतोऽस्मि तस्मै। भगवते प्रणतोऽस्मि तस्मै। भगवते प्रणतोऽस्मि तस्मै। यन्नाभिसिन्धुरुह काञ्चन लोकपद्मगर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै। यन्नाभिसिन्धुरुह काञ्चन लोकपद्मगर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै। यन्नाभिसिन्धुरुह काञ्चन लोकपद्मगर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै। कल्पान्त एतदखिलं जठरेण गृह्णन्। शेते पुमान् स्वदृगनन्तसखस्तदङ्के। यन्नाभिसिन्धुरुह काञ्चन लोकपद्मगर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै। Good. I will repeat these four verses that we learned today, and then we will move on to contemplation. भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गः भूयादनन्तमहताममलाशयानां येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिं नेष्ये भवद्गुणकथामृतपानमत्तः। तेन स्मरन्त्यतितरां प्रियमीशमर्त्यं ये चान्वदः सुतसुहृद्गृहवित्तदाराः ये त्वब्जनाभभवदीयपदारविन्दसौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। तिर्यङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्थविष्ठमजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः। कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसखस्तदङ्के यन्नाभिसिन्धुरुहकाञ्चनलोकपद्मगर्भे द्युमान् भगवते प्रणतोऽस्मि तस्मै।